ପିଢା ଉପରେ କଳସ ବସିବ ନା କଣ? କଳସ ଏଇଠି ହଁ, ବସିବ। ତା ଉପରେ ପିଢା। ହଁ, ସେଇଠି ଥୋଇଦେ, ତା ସାଇଡରେ ଥୋଇଦେ ଇଏଟା। ତୋଠୁ ଟିକେ ସାଇଡ କରିକି। ହଁ, ବାସ୍ ହେଲା ଆଉ କଣ? ତାଙ୍କ ଆଗକୁ ରାମଟା ଥୋଇଦେଲେ। କଣ୍ଟା ବାହାର କର, ତା ଭିତରେ ଅଛି। ତାକୁ କାଟିକି କାଟିଦେନି। ଏଡ଼େ ନବା ନବା ଗରମ ହେଇଯିବ। ନଡ଼ିଆ କଥା ଭୋଗ ଆଣିଛି। ଚାଲ ଚାଲ ଜାନି। ଆମ ଏଠୁ ଟିକେ ଗୁଡ଼ ନେଇ ଆସିବା। ନା, ଏଇଟା ଦହି ଲୋ, ଘିଅ ନୁହଁ। କ୍ଷୀର, କ୍ଷୀର ସେପଟେ। ସେ ବାପା ରେ ବାପା। ନଡ଼ିଆ କଟା ହାଡ଼କୁ ଥୋଇଦେଲି ମାରିଦେଇଛି। पापं पापात्मा पापसम्भवः पुनरिकात्मसर्वपापहरोदय पवित्रं पवित्रवा सर्वागस्तागत विवादस्मदे पुण्यभ्यन्तरं सृजेः। ॐ श्री विष्णवे नमः, श्री विष्णवे नमः, श्री विष्णवे नमः। ॐ वटमन्त्रस्य ब्रह्मारोषि गायत्री छन्द वटरुद्र देवता। ॐ ह्रीं श्रीं क्रीं क्रीं क्लौं टुकाय नमः। वटुग्रहणे विनियोगः। ଏଇଟା କାହିଁ ପକଉଛୁ? स्वस्ति पुण्यः पुण्यं ଉପାସ ରୂପଚନ୍ଦ୍ର ମଧ୍ୟ ଗଣପତି ଆଦି ପଞ୍ଚଦେବତା ପୂଜା, ରାମନବମୀ ପୂଜା କର୍ମାରମ୍ଭିକ ସଂକଳ୍ପ କାର୍ଯ୍ୟାଦିବାର ଗ୍ରହଣ କ୍ଷେତ୍ରାଣି ଏକାଦଶତା ଫଳଦା ଭବନ୍ତୁ, ଶୁଭାନିର୍ଭବନ୍ତୁ, ଶୁଭଂ ଭବନ୍ତୁ। ଓಂ ଚନ୍ଦନସ୍ୟ ମହାପୁଣ୍ୟଂ ପବିତ୍ରଂ ପାପନାଶନଂ ଆପଦାଂ ହରନ୍ତେ ନିତ୍ୟ ଲକ୍ଷ୍ମୀ ବସନ୍ତେ ସର୍ବଦା। ଓಂ ସର୍ବମଙ୍ଗଳ ମଙ୍ଗଲ୍ୟେ ବରଣେ ବରଦଂ ଶୁଭଂ ନାରାୟଣ ନମସ୍ତେ। ପତୟ ନମଃ ବିମସ୍ତଃ ଗଣପତୟ ନମଃ ଗଣପତୟ ମା ବାହ୍ୟାମି ଗଣପତ ବ୍ୟସ୍ତ୍ରାଗଚ୍ଛ। ଓಂ ଭୂମିରସ୍ୟ ସର୍ବମଙ୍ଗଲ୍ୟ ମଙ୍ଗଲ୍ୟ ବରଣେ ବରଦଂ ଶୁଭଂ ନାରାୟଣ ନମସ୍କୃତଂ ସର୍ବକର୍ମାଣि କାରିତ ବିଦ୍ୟାତ ସିଦ୍ଧାନ୍ତ ବିରତଂ ସୁରାସୁରः ସର୍ବବିଘ୍ନ ବିନାଶାୟ ଗଣାଧିପତ ନମଃ ନମସ୍ତୁଃ। ଭୂମିରସ୍ୟ ଦ୍ୱିତୀୟ କଳସ। ଓಂ ଭୂମିରସ୍ୟ ଦ୍ୱିତୀୟସ୍ୟ ବିଶ୍ୱସ୍ୟ ବିଷଧାୟା ଧରିତ୍ରୀ ଗଚ୍ଛ ପୃଥିବୀଗନ୍ଧ ପୃଥିବୀମାହିଷେ। ଓಂ ଧାନ୍ୟମାସେ ଧନଦେବାनं ଧ୍ୟାନୋନି ଧନଯଜ୍ଞಂ ଆଦି ଉଦ୍ରାକ୍ଷ ପୁଷ୍ପାणि ଭୂଷଣः। ଓಂ ନମଃ ଗଣନ୍ତାनं ଗଣପତିं ହवामहे प्रणतानं प्रकृतिं हवामहे दिद्वान्तां निधिपतिं हवामहे वसो मम। गं भूर्भुवः गणपतव्य नमः गणपते मा वाह्यामि गणपतव्य आगच्छ आगच्छ हर्षिष्ठात्राधिष्ठानं पूजाग्रहणं श्रीसते लक्ष्मी सर्वत्रा बहुरात्र पारुष्णक्षेत्राणि रूपपातमीशानं सर्वलोकेकमीशानं गुणमीशानं। ॐ नमः महालक्ष्मीदेव्ये नमः। ॐ सिन्धुरे प्रार्थने सुघनसावत ब्रह्म्यरष्टनवादि काष्ठाप भिन्नमानः। ॐ गन्धद्वारं ॐ इन्द्रादिजमनुवृत्तं वरुणनिरधनाधपः पुष्पाणि भूषणं। ॐ ନମଃ ସୂର୍ଯ୍ୟ ସମକାରକଜ୍ଞं। କଣ କହୁଛ କି? ତୁ ଆଇନୁ? ଦିବଶୁକ୍ରं କ୍ରିୟାଭବ କେତୁରେତଂ ପ୍ରୟଚ୍ଛନ୍ତ ମମାୟୁର୍ବଳବନ୍ତା। ଓಂ ଆଦିତ୍ୟାଦି ନବଗ୍ରହ ପୂଜାଂ ଦେବତାଖ୍ୟ ପୁଷ୍ପାणि ଭୂଷଣାं ରୁଦ୍ର କଣ୍ଠେ ବିଷ୍ଣୁ ଭଗବଦ୍ଗୀତା ଅଧଃ କୃତେ ବ୍ରହ୍ମା मध्ये ମାତୃଗଣାଶ୍ରିତः କୋକୋସ୍ତ ସାଗରସପ୍ତः ସପ୍ତଦୀପାଶ୍ଚ ମେ ଧନେः ଉଦरे सर्वतीर्थानि चिन्तयेतां प्रबोधयः। ॐ घटं स्थाने स्तेन स्थिरो भव। घटं स्थाने स्तेन स्थिरो भवः। अभिविद्यातं सिद्धातं पूजतं सुरासुरः सर्वविघ्न विनाशाय गणाधिपतये नमः। गङ्गे सर्वगोदावरी सरस्वती नर्मदे सिन्धु कावेरेः जले सनि सन्दभोगः कुरुक्षेत्र गया गङ्गाः प्रवास पुष्करिणीता एतानि पुनित्थानि गणपत्यादि पञ्चदेवता पूजा रामनवमी पूजा कर्मारम्भिक संकल्प काल भूर्भुवः सवितुर्वर्णं भर्गदेव सधिमहि देवं। ఓం నమ రామ రామాయ రామ లక్ష్మణాయ ఏకం స్థానం సూర్యగం స్థానం నమః రామాయస్తాయ లక్ష్మణాయ ఏషం తులసిదళ సమర్పయామి నమః। ఓం రామ రామాయ రామ లక్ష్మణాయ స్తాయ ఏషం గంధర్వారం గ్రదుస్తః నిత్యపురుషంకరే శ్రేः కేశవరే సర్వభూతానం రామీమం శ్రేः। सिन्दूरेव प्राधिनेषु घनस्यावर्तं ब्रह्म्यः रत्नबाजे काश्यापपिनमानः। ॐ तद्विष्णु परम पवित्रः सदा वसन्तयं श्रियः देवीभ्यं चखुरादायं श्रीकृष्णाय गोविन्दाय गोविन्दोद्भवाय नमात्माय नमस्काय ते समासं नमः। आसनं स्थापयामि जलधारं स्वाहा देवी देवपुष्पाणि आवृत्य मुखवस्त्रं प्रदर्शयामि। ॐ निविकनयनाभिराम कस्तूरिकागन्धजुगदं निवेपरधरमणिमयं देवं नमः। तद्विष्णु परमपवित्र सदा वसन्तयं पाद्यं नमः पाद्यं मुद्रां धारं पुष्पाणि आवृत्य ॐ नमे परनाभिराम कस्तूरिकागन्धजुगदं भारतिर्मयां देव परमे मुद्रां प्रदर्शयामि जलधारं स्वाहा देवापुष्पाणि अवृज्यः कवस्त्रं प्रदर्शयामि सोऽर्चनम् अक्षतं समर्पयामि नमः। ॐ नमः प्रचारं इमं देव गृहाणं परमेश्वरः मया निवेदिता भक्त्याः यजमानस्य कल्याणं हेतवे। ॐ तद्विष्णु परम पवित्रः दायं श्रीकृष्णाय शुद्धस्नानं नमः। ସେ ନଡ଼ିଆଟା ନଡ଼ିଆ ଅଛି ନା ଦେଲା ନଡ଼ିଆଟା। ॐ तद्विष्णु परम पवित्रः सदा वसन्तयं श्रियः देवीभ्यं चखुरादायं कृष्णाय गोविन्दाय गोपीजनवल्लभाय ॐ नमो राम रामाय रामचन्द्राय एतमात्राय भरति गङ्गा यमुनाच्च सरस्वती सरस्वती गङ्गोपी सप्तमन्दाकिनी तुलसी पाताले। अयं भगवानस्यः सदाकारकः। ॐ ब्रह्माय पादासनं नमः पाद्यं नमः अर्घ्यदपुंसा गन्धयं नमः पुष्पाणि पुष्पदीपं स्वाहा यथा विभागं नैवेद्यं सदाः नमः ब्रह्मण्य देवाय गोब्राह्मणहिताय स्वाहा जगदीताय कृष्णाय गोविन्दाय नमो नमः। ॐ नमः तद्विष्णु परमपवित्रं सदा वसन्तयं श्रियः विष्णुं चक्रादं श्रीकृष्णाय गोविन्दाय गोपीजनवल्लभाय नमः। व्रतं समर्पयामि। ଖାଇବୁ ନା ଭୋଗ ସରୁ ଖାଇବା କାଲି ଦେଲୁ କିଛି। ବାଲି ବିନା ବାଲିରେ ଖାଲି ଟାଇଲି ଘର ପା ହଉଛି ମାର୍ବଲରେ ପଡିଛି କିଛି ହବନି। କାହିଁକି ନା ବାଲିଟା ରୁହେ ବା ଉପରେ। କେମିତି ଏମିତି କରିବୁ ସେଟା ତ କହିବୁ। ଗୋବର ଗୋବର ଦେବି। ଓ ଲକ୍ଷ୍ୟ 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 ଗୋମୟ ଅଗ୍ନି ପଞ୍ଚାମନ୍ତ୍ରେଶ ଲକ୍ଷ୍ୟ ଗୋମୟ ଗୋମୟ ଅଗ୍ନି ପଞ୍ଚାମନ୍ତ୍ରେଶ ଅଗ୍ନି ଦେବତା ଅଗ୍ନି ଗ୍ରହଣ ନିର୍ଯୋଗ। ପଳେଇ ବସେ। ନା ଯିବନି। ଦେବୁ ନା। Thank। चन्द्रतराय तथा विभागं मूर्तकरणनैवेद्यं समर्पयामि गृहणं। କରୁ କରୁ ହେଇଯିବ। हरि ओं कर्पूर। ନା ଜଳ ଜଳ। ଆଉ ଦିନ ମା। ଟିକେ ଏଥିରେ ହାତ ଧୋଇ ପଡ଼। ଦେଖିଲେ ମୁଁ ଟିକେ ଆରେ ସେ ଯୋଉ ନଡ଼ିଆ ଏଇଟାକୁ ଟିକେ ପଛକୁ ଘୁଞ୍ଚେଇ ଦେ। भवभयहरं सर्वलोके ॐ तदा विष्णु परमपुत्रधावसन्तयं श्रीदेवी चक्रादं कृष्णाय गोविन्दाय गोपीजनवल्लभाय रामलक्ष्मणाय ନା ମୁଁ ଦେଇଦେବି। नवशरणारपास्तवशरणारविन्दजुगळे पादपद्मे स्वचन्द्र भक्ति सपुष्पाञ्जलि समर्पयामि। ॐ कस्तूरिकं तिलकं ललाटपटले वृक्षस्थले कौस्तुभं साग्निवरगजभक्तं वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं श्रयितं कण्ठे मुक्तामणि गोपाल ଜଣେ ଆଦେଇ କରିକି ନେଇକି परमात्मने नमः। बलभद्राय सुभद्राभ्यां जगन्नाथाय नमः। ॐ तद विष्णु परं पवित्रं सदा वसन्तं श्रेयः देवी भद्रभ्रातं कृष्णाय गोविन्दाय गोपीजनवल्लभाय ॐ राम रामाय लक्ष्मणसीताय पादपद्मतवचरणारविन्दजुगळे सचन्दन भक्ति सपुष्पाञ्जलि समर्पयामि तयोः ग्रहणं प्रभु। ॐ खर्वस्त्रं तनुगजेन्द्रवदनं लम्बोदरं सुन्दरं पश्चान्तमदगन्धलुबुधं व्यालोलं अन्नस्थलं दन्ताघातविदलितागिरिवरे सिन्धुरं शोभाकरं वन्दे शैलसुतासुतं गणपते सिद्धिप्रदो कामद। ॐ नमः गणेश विघ्नेश गिरिजानन्दनं प्रभो मम विघ्नेश नित्याय सर्वसिद्धे प्रतिभव। ॐ श्री श्री नमः गणनाथाय तव पादपद्मतव शरणारविन्दजुगळे सचन्दन ब्राह्मण। ବସି ପଡ଼। ଲକ୍ଷ୍ମୀ ସପତ୍ନା ମହାରାତ୍ର ଈଶାନଂ କଳସଟା ଆଜି ପକେଇଦେବା ନା ରୁହେ କଳସ? ମଣ୍ଡଳଟା କଣ? ସେ ଆସିବେ ତ।